ओम श्रीमन्महागणाधिपतये नमः। श्रीगुरुभ्यो नमः। श्री सरस्वत्यै नमः। हरि ओम। अद्य पंचांगः अस्य श्री विश्वावसु नाम संवत्सरस्य उत्तरायणे शिशिर ऋतु माघमासे शुक्लपक्षे अद्य प्रतिपदायां तिथौ वासराद्वासरस्तु इन्दुवासरयुक्तायाम् अद्य दिवसनक्षत्रे उत्तराषाढानक्षत्रे महानक्षत्रे उत्तराषाढानक्षत्रे मकरस्थिते श्रीसूर्ये मकरस्थिते चन्द्रे मिथुनस्थिते देवगुरौ मीनस्थिते शनेषु शेषेषु गृहेषु यथा यथा स्थानानि तत्सु वज्रनाम योगे किंस्तघ्ननामकरणे एवं गुणविशेषणविशिष्टायां शुभतिथौ तिथेश्च श्रियमाप्नोति वारादायुष्यवर्धनं नक्षत्राधरते पापं योगाद्रोगनिवारणं करणात्कार्यसिद्धिं च पञ्चाङ्गफलमुत्तमम् इत्येतानि स्मरन् नित्यं गङ्गास्नानफलं लभेत। शुभं ब्रूयात्। लोकाः समस्ताः सुखिनो भवन्तु। सर्वे जनाः सुखिनो भवन्तु। श्रीकृष्णार्पणमस्तु। हरि ओम। स्वस्ति।